Namaste devotees. On this Thursday, let's listen to a very powerful Guru Mantra. The speciality of this Guruvar is that today it is Pushamrita Yoga. The name of this mantra is Shri Dattaveda Pada Stuti Mantra. By listening to this awesome, auspicious and powerful mantra, mental peace will be obtained, sins will be destroyed and difficult situations will go away. Listen to this mantra today in the morning and evening for 108 times each with faith and devotion. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते
भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते
भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते
भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते
भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम् वैश्वानराय दत्त्वान्नं विधिलब्धं सदैवते भवामो भजने सक्ता अस्माकं शृणुधीहवम्